ओम श्री परमात्मने नमः। गीताभ्यासे 11-29 यथा प्रदीप्तं ज्वलनं पतंगा। यथा प्रदीप्तं ज्वलनं पतंगा पदच्छेदः। यथा प्रदीप्तं ज्वलनं पतंगाः पत विशन्ति नाशाय समृद्धवेगाः। पदच्छेदः। विशन्ति नाशाय समृद्धवेगाः। तथैव नाशाय विशन्ति लोकाः। पदच्छेदः। तथा एव नाशाय विशन्ति लोकाः। स्तवापि वक्त्राणि समृद्धवेगाः। पदच्छेदः। तव अपि वक्त्राणि समृद्धवेगाः। This is from the visarga of this visarga, lokast. So because it has been made lokaha here it would be tava api vaktrani samruddhavegaha. वाक्यांशशः विश्लेषणम्। उद्देश्य विभागे कर्तृपदीयः, विधेय विभागे कर्मपदीयाः अन्ये सुबन्ताः विधेयाः अव्ययानि कृदन्ताः तिङन्ताः। समृद्धवेगाः पतंगाः प्रदीप्तं ज्वलनं नाशाय यथा विशन्ति। समृद्धवेगाः लोकाः वक्त्राणि तव नाशाय तथा एव अपि विशन्ति. In 1b, the word tava has to be connected with vaktrani, tava vaktrani, not with nashaya, tava nashaya. The rule of proximity has to be observed. The word tava has better proximity with vaktrani and not with nashaya. See, tathaiva nashaya vishanti lokaha tavapi vaktrani, tava vaktrani. Nasha is in the previous line. So proximity has to be kept in mind. अन्वयशः शब्दाभ्यासः। यथा समृद्धवेगाः पतंगाः प्रदीप्तं ज्वलनं नाशाय विशन्ति। यथा जस्ट एज अव्ययम्। समृद्धवेगाः समृद्धवेग विशेषणम्। अत्र पुल्लिङ्गं प्रथमा बहुवचनं। समृद्धः वेगः यस्य सः समृद्धवेगः बहुव्रीहि। समृद्धः समृद्ध सम प्लस रुद्ध धातोः क्त विशेषणं समृद्ध एनरिच एनहांस इंक्रीज। अत्र पुल्लिंगं प्रथमा एकवचनं रुद्ध रुधुं रुधुं रुद्धौ टू इंक्रीज टू प्रॉस्पर टू ग्रो। दिवादिः चतुर्थगणीयः परस्मैपदी अकर्मकः सेड। और रुद्ध रुधुं रुद्धौ टू इंक्रीज टू प्रॉस्पर सेम मीनिंग। स्वादिः पंचमगणीयः परस्मैपदी सकर्मकः सेट। वेगः स्पीड पुल्लिंगं प्रथमा एकवचनं। पतंगाः पतंग मॉथ पुल्लिंगं प्रथमा बहुवचनं। पतंगः पतन उत्प्लवन गच्छति गम ड। अ बर्ड नृपः पतंगं समधत्तपाणिना। दि सन विकसति पतंगस्योदये पुंडरीकम्. This is from Uttaratyam Chaitam. A moth, locust or grasshopper. Patangvad vannimukham vivikshuhu. Vannimukham. In the mouth of the fire. Vivikshuhu. Launch themselves. Pradiptam. Pradip dhatoh kta visheshanam pradipta. A flame. अत्र नपुंसकलिंगम द्वितीया एकवचनम। ज्वलनम ज्वलन व्हाट इज अ ग्लो नपुंसकलिंगम द्वितीया एकवचनम। नाशाय नाश डिस्ट्रक्शन पुल्लिंगम चतुर्थी एकवचनम। विशन्ति विष धातोः लटि प्रथम पुरुषः बहुवचनम। विष विषं प्रवेशने टू एंटर। तुदादिः षष्ठगणीयः परस्मैपदी सकर्मकः अनिट। तथा एव समृद्धवेगाः लोकाः तव वक्त्राणि अपि नाशाय विशन्ति। तथा in the same manner अव्ययम् एव only अव्ययम्। लोकाः लोक person people when plural पुल्लिंगम
प्रथमा बहुवचनम, तव युष्मत् सर्वनाम, षष्ठी एकवचनम, वक्त्राणि वक्त्र नपुंसकलिंगम, द्वितीया बहुवचनम, वक्त्रम वक्ति अनेन वच करणे स्ट्रन, द माउथ द फेस, अपि also अव्ययम। अन्वयार्थः यथा समृद्धवेगाः पतंगाः प्रदीप्तं ज्वलनं नाशाय विशन्ति, just as with full speed samruddhavega the moths enter into the flaming fire for their own destruction, तथा एव समृद्धवेगाः लोकाः तव वक्त्राणि अपि नाशाय विशन्ति। In the same manner, the worlds also do enter for their own destruction with full speed into the mouths of yours. छंदो विशेषण यथा प्रदीप्तं ज्वलनं पतंगाः, एकादश अक्षराणि। यथा प्र एका द्वे एका, दीप्तं ज्व द्वे द्वे एका, ल नम प एका द्वे एका, द्वे द्वे मात्राः। जत ज ग ग गणैः उपेन्द्रवज्रा वृत्तम्। विशन्ति नाशाय समृद्धवेगाः, एकादश अक्षराणि। विशन्ति एका द्वे एका, नाशाय द्वे द्वे एका, समृद्ध समृद्ध ओके एका द्वे एका, वेगाः द्वे द्वे मात्राः। अगेन जत ज ग ग गणैः उपेन्द्रवज्रा वृत्तम्। तथैव नाशाय विशन्ति लोकाः, एकादश अक्षराणि। तथैव एका द्वे एका, नाशाय द्वे द्वे एका, विशन्ति एका द्वे एका, लोका द्वे द्वे मात्राः। अगेन जत ज ग ग गणैः उपेन्द्रवज्रा वृत्तम्। स्तवापि वक्त्राणि समृद्धवेगाः, एकादश अक्षराणि। स्तवापि एका द्वे एका, वक्त्राणि द्वे द्वे एका, समृद्ध एका द्वे एका, वेगाः द्वे द्वे मात्राः। जत ज ग ग गणैः उपेन्द्रवज्रा वृत्तम्। अस्मिन् एकादशाध्याये 29तमे श्लोके उपेन्द्रवज्रा छन्दः, all are उपेन्द्रवज्रा, so total उपेन्द्रवज्रा छन्दः, unlike previously it used to be upajati छन्दः। स्वाध्यायः, notes of self-study. The simile here is of moth who have an inherent tendency to be attracted to pradiptam jwalanam, anything that is aglow, however hot it be. This brings to mind karyate yavasha karma sarva prakritijaih gunaihi 3-5. Everything, every being is avashaha, sarvaha avashaha, and gets indulging in karma karyate, by the dint of prakritijaih gunai, inherent character. Everyone is caused to act in spite of himself by the gunas born of nature. Whereas the moth would go to pradiptam jwalanam due to the gunas born of nature, can that be said to be the prompt that samruddhavegaha lokaha tavaktrani api nashaya vishanti? I think it is he who is creating that pull. There is a difference between one rushing by oneself and one being pulled. Isn't that right? Here the case seems to be of one being pulled. Who can escape the pull of the destiny? Since destiny is commanded by him, devotion and submission to him is the way to let things happen smoothly, not by a pull or push, not by a hurry or rush, not samruddha vegaha. Shubhamastu.